ओम सहस्रशीर्षा पुरुषः सहस्राक्षः सहस्रपाद भूमिं विश्वतो भृत्वा प्रत्यतिष्ठद्दशाङ्गुलम् पुरुष एवेदगं सर्वम् यद्भूतं यच्च भव्यम् उदामृतत्वस्येषानः यदन्नेनातिरोहति एतावानस्य महिमा ततो ज्यायागश्च पूरुषः पादोऽस्य विश्वाभूतानि पादस्यामृतं दिवि पादोर्भवदेत् पादोऽस्येह भवात् पुनः ततो विश्वं व्यक्रामत् आसनानशने अभि तस्माद् विराट जायत विराजो अधिपूरुषः जातो अत्यरिच्यत पश्चाद्भूमिमथो पुरः यत्पुरुषेण हविषा एवा यज्ञमतन्वत तन्तो अस्यासीताज्यम् ग्रीष्मयुध्मः शरद्धविः सप्तास्यासन् परिधयः सप्त समिधः कृताः देवायज्ञन्तन्वानाः अबध्नन् पुरुषं पश्यन् यज्ञं बर्हिषि प्रोक्षन् पुरुषं जातमग्रतः देव अयजन्त साध्यार्षयश्च ये तस्माद्यज्ञात् सर्वहुतः संभृतं वृषदाज्यम् अशोकस्तागश्चक्रे वायव्यान् अरण्यान् ग्राम्याश्च ये तस्माद्यज्ञात् सर्वहुतः सामानि जज्ञिरे छन्दागंसि जज्ञिरे तस्मात् यजस्तस्मादजायत तस्मादश्वा अजायन्त एके च भयादतः गावो हजग्निरे तस्मात् तस्माज्जाता अजावयः पुरुषं व्यदधुः व्यकल्पयन् पञ्चमस्य कौ बाहो बाहुरुपादावुच्येते ब्राह्मणस्य मुखमासीत् बाहुराजन्यः कृतः
पूरो तदस्य यद्वैश्यः अभ्यागं शूद्रो अजायत चन्द्रमा मनसो जातः चक्षुः सूर्यो अजायत आदिन्द्रश्चाग्निश्च प्राणाद्वायुरजायत आभ्या आसीदन्तरिक्षम् शीर्ष्णोद्योः समवर्तत आभ्यां भूमिर्दिशश्रोत्रात् तथा लोकागम् अकल्पयन् वेदाहमेतं पुरुषं महान्तम् आदित्यवर्णं तमसस्तु पारे सर्वाणि रूपाणि विजित्य धीरः नामानि कृत्वाभिवदन् यदास्ते धाता पुरस्ताहत्यमुदा जहर शक्रः प्रविद्वान् प्रतिशश्चतस्रः एवं विद्वानमृत इह भवति नान्यः पन्था अयनाय विद्यते येन यज्ञमगजन्त देवाः तानि धर्माणि प्रथमान्यासन् देहनाकं महिमानः सजन्ते यत्र पूर्वे साध्याः सन्ति देवाः यः सम्भूतः पृथिवीरसाच्च विश्वकर्मणः समवर्तताधि त्वष्टा विदधद्रूपमेति तत्पुरुषस्य विश्वमाजानमग्रे वेदाहमेतं पुरुषं महान्तम् आदित्यवर्णं तमसः परस्तात् तमेवं विद्वानमृत इह भवति नान्यः पन्था विद्यते जनाय प्रजापतिश्चरति गर्भे अन्तः अजायमानो बहुधा विजायते तस्य धीराः परिजानन्ति योनिम् मरीचीनां पदमिच्छन्ति वेधसः देवेभ्य आतपति यो देवानां पुरोहितः पूर्वो यो देवेभ्यो जातः रुचाय ब्राह्मये रुचं ब्राह्मं जनयन्तः देवा अग्रे तदब्रुवन् त्वैवं ब्राह्मणो विद्यात् तस्य देवा सन्वशे श्रीश्च ते लक्ष्मीश्च पत्न्यौ अहोरात्रे पार्श्वे नक्षत्राणि रूपाणि अश्विनौ व्यातम् इष्टं मनिषाण अमुं मनिषाणा सर्वं मनिषाणां हरिणीं सुवर्णरजतस्रजा चन्द्रान् हिरण्मयीं लक्ष्मीं जातवेदो महावः आवह जातवेदो लक्ष्मीमनपगामिनी यस्यां हिरण्यं विन्देयङ्गामश्वं पुरुषाणः अश्वपूर्वां रथमध्यां हस्तिनादप्रबोधिनी श्रियं देवीमुपक्वये श्रीर्मालिनी मालिनी सूर्यां हिरण्मयीं लक्ष्मीं जातवेदो महावः आवह जातवेदो लक्ष्मीमनपगामिनी यस्यां हिरण्यं प्रभूतं गावो दास्योऽश्वान् विन्देयं पुरुषाणः पद्मप्रिये पद्मिनि पद्महस्ते पद्मालये पद्मदलायताक्षी विश्वप्रिये विष्णुमनोनुकूले त्वत्पादपद्मं मयि सन्निधत्स्व जय जातश्रिज निर्याजश्रिजम्बजो जरितृभ्यो दधातु श्रियं वसाना अमृतत्वमायन् भवन्ति सद्यः समिधा
निधद्यो न सृज एवैनं तच्छृजामा दधाति सन्ततमृचा वषत्कृत्यं सन्धत्तं सन्धीयते प्रजया पशुभिः य एवं वेद ॐ महादेव्यै च विद्महे विष्णुपत्न्यै च धीमहि तन्नो लक्ष्मीः प्रचोदयात् ॐ महादेव्यै च विद्महे विष्णुपत्न्यै च धीमहि तन्नो लक्ष्मीः प्रचोदयात् भूमिर्भूम्नाद्योर्वरिणान्तरिक्षं महित्वा उपस्थिते देव्यदि ते किमन्नादमन्ना ध्यायादधे आयङ्गो वृष्टिरक्रमीदसनन् मातरं पुनः पितरं च प्रजान् सुवः त्रिगुंशद्धामविराजति वाक्पतङ्गाय शिश्रिये प्रत्यस्य वहद्युभिः अस्य प्राणादपानत्यन्तश्चरति रोचनाय यख्यन्महिषः सुवः यत्त्वा क्रुद्धः परोपमन्युना यदवत्या कल्पमग्ने तत्तव पुनस्त्वद्दीपयामसि यत्ते मन्युपरोक्तस्य पृथिवीमनुदध्वसे आदित्या विश्वे तद्देवा वसवश्च समाभरन् मेदिनी देवी वसुन्धरा स्याद्वसुधा देवी भासवी ब्रह्मवर्चसः पितॄणां श्रोत्रं चक्षुर्मनः देवी हिरण्यगर्भिणी देवी प्रसोदरी सदने सत्यायने सीता समुद्रवती सावित्री हनो देवी मह्यगी महाधरणी महर्यतिष्ठा शृङ्गे शृङ्गे यज्ञे यज्ञे विभीषणी इन्द्रपत्नी व्यापिनी सरसरिदिह्या वायुमती जलसजनी श्रियन्धा राजा सत्यन्धो परिमेदिनी सोपरिधत्तङ्गाय विष्णुपत्नीं महीं देवीं माधवीं माधवप्रिया लक्ष्मीं प्रियसखीं देवीं नमाम्यच्युतवल्लभा धनुर्धरायै विद्महे सर्वसिद्ध्यै च धीमहि तन्नो धरा प्रचोदयात् धनुर्धरायै विद्महे सर्वसिद्ध्यै च धीमहि तन्नो धरा प्रचोदयात् शृण्वन्ति श्रोणाममृतस्य गोपा पुण्यामस्य उपशृणामि वाचम् महीं देवीं विष्णुपत्नीमजोर्या प्रतीचीमेनागं हविषाय जामः त्रेधा विष्णुरुगायो विचक्रमे महीं दिवं पृथिवीमन्तरिक्षम् स्वश्रोणैति श्रव इच्छमाना पुण्यग्श्लोकै यजमानाय कृण्वती गृणाहि घृतवती सवितराधिपत्यैः पयस्वति रन्तिराशानो अस्तु शिवादिशां विष्णुपत्न्यघोराश्चेषाना सहसो
यामनोता बृहस्पतिर्मातरिष्वतमायुः सन्धुवाना वाता अभिनो गृणन्तो कम्भो दिवो धरुणः पृथिव्या अस्येषाना जगतो विष्णुपत्नी सन्नो मित्रः संवरुणः तन्नो भवत्वरिझमा सन्न इन्द्रो बृहस्पतिः तन्नो विष्णुरुक्रमः नमो ब्रह्मणे नमस्ते वायो त्वमेव प्रत्यक्षं ब्रह्मासि त्वामेव प्रत्यक्षं ब्रह्म वदिष्यामि ऋतं वदिष्यामि सत्यं वदिष्यामि तन्मामव पृथिवी शर्म विश्वमिदं जगत् शर्म चन्द्रश्च सूर्यश्च शर्म ब्रह्म प्रजापति भूतं वदिष्ये भुवनं वदिष्ये तेजो वदिष्ये यशो वदिष्ये तपो वदिष्ये ब्रह्म वदिष्ये सत्यं वदिष्ये तस्मात् अहमिदमुपस्तरणमुपस्तरणमुपस्तरणं मे प्रजायै पशूनां भूयादुपस्तरणमहं प्रजायै पशूनां भूयासं प्राणापानौ मृत्योर्मापारं प्राणापानौ मामाहासेष्टं मधुमनिष्ये मधुजनिष्ये मधुवक्ष्यामि मधुवदिष्यामि मधुमती देवेभ्यो वाचमध्यासगं शुश्रूषेण्यां मनुष्येभ्यस्तं देवा अवन्तु शोभायै पितरनुमदन्तु ॐ शान्ति शान्ति शान्तिः संयोरावृणीमहे गातं यज्ञाय गातुं यज्ञपतये दैवी स्वस्तिरस्तु नः स्वस्तिर्मानुषेभ्यः ऊर्ध्वञ्जिगातु भेषज तन्नो अस्तु द्विपदे पञ्चतुष्पदे ॐ शान्ति शान्ति शान्तिः शन्नो वातः पवतां मातरिश्वासन्नस्तपतु सूर्यः हानि सम्भवन्तु नः सगोरात्रि प्रतिधीयता समुषानो यच्छतु समादित्य उदेतु नः शिवानः सन्तमा भव सुवृढीका सरस्वती माते व्योमसन्दृशी विनायैवास्त्वशिवास्तु त्वमन्तो भूयास्ममावास्तु स्थित्स्मक्यवास्तु स भूयात् यस्मान् वेष्टियं च भयं द्वेष्माः प्रतिष्ठाते प्रतिष्ठावन्तो भूयास्ममा
प्रतिष्ठायाश्चित्मह्यप्रतिष्ठः स भूयात् योऽस्मान् वेष्टियं च वयं विस्मः आवातवाहि भेषजं विवातवाहि यद्रपः सर्वं हि विश्वभेषजो देवानां दूतयीयसे द्वाविमौ वातौ वात आसिन्धोरापरावतः दक्षं मे अन्य आवातु परान्योवातु यद्रपः ततो वातते गृहे वृतस्य निधिरिहितः ततो नो देहि जीवसे ततो नो देहि भेषजम् ततो नो मह आवह वात आवातु भेषज शम्भोर्मयो भूर्नो हृदे प्रणआयोगं शितानिषत् इन्द्रस्य गृहसितं त्वा प्रपद्ये स गुह्यास्वः सहयन्मे अस्ति तेन भूः प्रपद्ये भुवः प्रपद्ये सुवः प्रपद्ये भूर्भुवः सुवः प्रपद्ये वायं प्रपद्येनात्ता एवतां प्रपद्ये स्मानमाखणं प्रपद्ये प्रजापते ब्रह्मकोशं ब्रह्म प्रपद्य ॐ प्रपद्ये अन्तरिक्षम् पूर्वान्तरं बृहदग्नयः पर्वताश्च ययपातस्वस्य स्वस्तिमान्तया स्वस्य स्वस्तिमानसानि प्राणापानौ मृत्युर्मापातं प्राणापानौ मामा हरिष्टं मयि मेधा मयि प्रजा मय्यग्निस्तेजो दधातु मयि मेधा मयि प्रजा मयेन्द्रियं दधातु मयि मेधा मयि प्रजा मयि सूर्यो धाजो दधातु युभिरक्तुभिः परिपातमस्मानरिष्टेभिरश्विना सौभगेभिः तन्नो मित्रो वरुणो मामहन्तामदितिः सिन्धुः पृथिवी उत द्यौः कयानश्चित्र आभुवदूति सदा वृधः सखा कया सचिष्ठजावृता कस्त्वा सत्यो मदानाम् मगंहिष्ठो मत्सदन्धसः राचिदारुजे वसु अभीषु नः सखीनामविता जरितॄणाम् शतं भवास्योतिभिः पयस्सु पर्णा उपसेदुरिन्द्रम् प्रियमेधाऋषयो नाधमानाः अपध्वान्तवो नुहि बुद्धिचक्षुर्ममुध्यस्मान् निधजेव बद्धान् शन्नो देवीरभीष्टय आपो भवन्तु भीतये
वायोरभिश्रवन्तु नः ईशानावार्याणां क्षयन्तिश्चर्षणीनाम् अपोजाचामि भेषज सुमित्राणापौषधयः सन्तु दुर्मित्रास्तस्मै भूयासुर्योऽस्मान् द्वेष्टियम् च वयम् द्विष्मः पोहिष्ठामयो भुवस्तान ऊर्जे दधातना महेरणाय चक्षसे यो वः शिवतमोरसस्तस्य भाजयते हनः उषतीरिव मातरः मा अरङ्गमामवोजस्य क्षयाय जुन्वथा आपो जनयथा च नः पृथिवी शान्ता साग्निना शान्ता सा मे शान्ता सुजगं शमयतु अन्तरिक्षगं शान्तं तद्वायुना शान्तं तन्मे शान्तगं सुजगं शमयतु शान्ता सादित्येन शान्ता सा मे शान्ता सुजगं शमयतु पृथिवी शान्तिरन्तरिक्षगं शान्तिर्दिशः शान्तिरवान्तरदिशा शान्तिरग्निः शान्तिर्वायुः शान्तिरादित्यः शान्तिश्चन्द्रमा शान्तिर्नक्षत्राणि शान्तिरापः शान्तिरोषधयः शान्तिर्वनस्पतयः शान्तिर्गौः शान्तिरजा शान्तिरश्वः शान्तिर्पुरुषः शान्तिर्ब्रह्म शान्तिर्ब्राह्मणः शान्तिः शान्तिरेव शान्तिः शान्तिर्मे अस्तु शान्तिः तयाहगं शान्त्या सर्वशान्त्यामह्यं विपदे चतुष्पदे च शान्तिं करोमि शान्तिर्मे अस्तु शान्तिः श्रीश्च ह्रीश्च धृतिश्च तपो मेधा प्रतिष्ठा श्रद्धा सत्यं धर्मश्चैतानि मोत्तिष्ठन्तमनोत्तिष्ठन्तु मामागश्रीश्च ह्रीश्च धृतिश्च तपो मेधा प्रतिष्ठा श्रद्धा सत्यं धर्म अमृतागुम् अनु तक्षक्षुर्दे पुरस्तात् शुक्रमुच्चरते पश्येम शरदः शतं जीवेम शरदः शतं नन्नाम शरदः शतं मोदाम शरदः शतं भवाम शरदः शतगम् शृणवाम शरदः शतं प्रब्रवाम शरदः शतमजीरास्याम शरदः शतं यच्छसूर्यं ऋषे यउदगान् महतोर्नवात् विभ्र
राजमानः शरीरस्य मध्यात् समावृषभो लोहिता क्षसूर्यविपश्चिन्मनसा पुनातो ब्रह्मणश्चोतिर्न्यसि ब्रह्मण आणीसो ब्रह्मण आवपनमसि धारितेयं पृथिवी ब्रह्मणा महीधारितमेन नमः तदन्तरिक्षं दिवन्दाधार पृथिवीगं तदेवा यदहं वेद तदहं धारयामि मामद्वेदोऽधिमिश्रसत् मेधामनीषे मा विशदागं समेचे भूतस्य भव्यस्यावरुध्यै सर्वमायुरयाणि सर्वमायुरयाणि आभिर्गीर्भिर्यदतो न ऊनमाप्यायय हरिवो वर्धमानः यदा स्तोत्रेभ्यो महिगो त्रारुजासि भोयिष्ठभाजो अधते श्यामा ब्रह्म प्रावादिष्पतन्नो मासीत् ॐ शान्ति शान्ति शान्तिः दीक्षां या आख्यास्यामः वर्णस्वरः मात्राबलम् सामसन्तानः इत्युक्तस्येक्षाध्यायः सहनौ यशः सहनौ ब्रह्मवर्चसः संहिताया उपनिषदं व्याख्यास्यामः पञ्चस्वधिकरणेषु अधिलाकमधिज्योतिषमधिवेद्यमधि प्रजमध्यात्मा सगुहिता इत्याचक्षते अथाधिलोका पृथिवी पूर्वरूपम् यौरुत्तररूपम् आकाशसन्धिः वायुस्सन्धानम् यधिलोकम् अथाधिज्योतिषम् पूर्वरूपम् आदित्य उत्तररूपम् आपसन्धिः वैद्युतसन्धानम् यधिज्योतिषम् अथाधिविद्याम् आचार्यः पूर्वरूपम् अन्ते वास्युत्तररूपम् विद्यासन्धिः प्रवचनगं सन्धानम् यधिविद्याम् अथाधिप्रजम् माता पूर्वरूपम् पितोत्तररूपम् प्रजासन्धिः प्रजननगं सन्धानम् यधिप्रजम् अथाध्यात्मा अधराहण पूर्वरूपम् उत्तराहनुरुत्तररूपम् वाक्सन्धिः चिह्वासन्धानम् यध्यात्मा इति मामहासंहिताः एवमेतामः संहिता व्याख्या
ख्याता वेदा धीयते प्रजया पशुभिः ब्रह्मवर्चसेनान्नाद्येन सुवर्ग्येन लोकेन यश्छन्दसा मृषभो विश्वरूपः छन्दोभ्योऽध्यमृतात् सम्बभूव समेन्द्रो मेधया स्पृणोतु अमृतश्च देवधारण भूयास शरीरं मे विचर्षणम् जिह्वा मे मधुमत्तमा कर्णाभ्यां भूरिविश्रुवन् ब्रह्मणः कोशोऽसि मेधया पिहितः श्रुतं मे गोपाया आवहन्ति वितन्वाना कुर्वाणा चिरमात्मनः वासागुंसि मम गावश्च अन्नपाने च सर्वदा ततो मे सृजमावह गोमसां पशुभिः सह स्वाहा आमायन्तु ब्रह्मचारिणः स्वाहा यशो जने सानि स्वाहा तेजानवस्य सोऽसानि स्वाहा तन्त्वा भगप्रविशानि स्वाहा समाभग प्रविश स्वाहा तस्मिन् सहस्रशाखे भगाहन्त्वजिमृजे स्वाहा यथा प्रवताजन्ति यथा मासा अहज्झरम् एवं मां ब्रह्मचारिणः प्रातराजन्तु सर्वतः स्वाहा प्रतिवेशोऽसि प्रमाभाहि प्रमापद्यस्व भूर्भुवस्सु वरिति वा एतास्तिस्रो व्याहृतयः तासामुहस्मै तान् चतुर्थी माहाचमस्य प्रवेदयते मह इति तद्ब्रह्मा स आत्मा अङ्गान्यन्या देवताः भूरिति वा अयं लोकः भवजित्यन्तरिक्षम् सुवरित्यसौ लोकः आदित्यादित्याः आदित्येन वाव सर्वे लोका महीयन्ते भूरिति वा अग्निः भव इति वायुः भवरित्यादित्याः मह इति चन्द्रमाः चन्द्रमसा सर्वाणि ज्योतिगुंषि महीयन्ते भूरिति वार्चः इति सामानि सुवरिति यजोगंषि मह इति ब्रह्मा ब्रह्मणा वाव सर्वे वेदा महीयन्ते भूरिति वै प्राणः भव इत्यपानः भरिति व्यानः अह इत्यन्नम् अन्नेन वाव सर्वे प्राणामहीयन्ते तावायेताश्चतस्रश्चतुर्धा चतस्रश्चतस्रो व्याहृतयः तायो वेदा सवेद ब्रह्मा सर्वेऽस्मै देवा बलिमावहन्ति तय एषोऽन्तर्हृतय आकाशः तस्मिन्नयं पुरुषो मनोमयः अमृतो
जातो हिरण्मयः अन्तरेण तालुके य एषस्तन इवावलम्बते सेन्द्रयोनिः यत्रासौ केशान्तो विवर्तते व्यपोह्यशीर्षकपाले भूरित्यग्नौ प्रतितिष्ठति भुव इति वायौ भूरित्यादित्ये मह इति ब्रह्मणे आप्नोति स्वाराज्यम् आप्नोति मनसस्पतिम् वाक्पतिश्चक्षुष्पतिः श्रोत्रपतिर्विज्ञानपतिः एतत्ततो भवति आकाशशरीरं ब्रह्मा तस्यात्मप्राणारामं मन आनन्दम् शान्तिसमृद्धममृतम् इति प्राचीनयोग्योपास्वा पृथिव्यन्तरिक्षं द्यौर्दिशो वान्तरदिशाः अग्निर्वायुरादित्यश्चन्द्रमा नक्षत्राणि आप ओषधयो वनस्पतय आकाश आत्मा इत्यधिभूत अथाध्यात्मा प्राणो व्यानोपान उदानः समानः चक्षुश्रोत्रं मनोवाक्त्वक् कर्ममागुंसक्यस्नावास्थिमज्जा एतदधिविधाय ऋषिरवोचते साङ्क्तं वा इदगुं सर्वम् पाङ्क्तेनैव पाङ्क्तज्ञस्पृणोतीति त्वमिति ब्रह्मा ओमितीदगं सर्वम् त्वमित्येतदनुकृतिः स्पवा अप्यश्रावयेत्याश्रावयन्ति ओमिति सामानि गायन्ति गुंसोमिति शस्त्राणि सगुंसन्ति ओमित्यध्वर्यो प्रतिकरं प्रतिगृह्णाति त्वमिति ब्रह्मा प्रसौति ओमित्यग्निहोत्रमनुजानाति त्वमिति ब्राह्मणः प्रवक्ष्यन्नाह ब्रह्मोपाप्नवानीति ब्रह्मैवोपाप्नोति कृतं च स्वाध्यायप्रवचने च सत्यं च स्वाध्यायप्रवचने च तपश्च स्वाध्यायप्रवचने च तमश्च स्वाध्यायप्रवचने च समश्च स्वाध्यायप्रवचने च अग्नयश्च स्वाध्यायप्रवचने च अग्निहोत्रं च स्वाध्यायप्रवचने च अतिथयश्च स्वाध्यायप्रवचने च मानुषं च स्वाध्यायप्रवचने च प्रजा च स्वाध्यायप्रवचने च प्रजनश्च स्वाध्यायप्रवचने च प्रजातिश्च स्वाध्यायप्रवचने च सत्यमिति सत्यवचाराधीतरः तप इति तपो नित्यः पौरुषिष्टिः स्वाध्यायप्रवचने एवेति नाको मौद्गल्याः तद्धि तपस्तद्धि तपः अहं वृक्षस्य रेरिवा कीर्तिः पृष्ठं गिरेरिव
त्वमपित्रो वाजिनीव स्वमृतमस्मि प्रविनगं सवर्चसं सुमेधा अमृतो क्षेताः इति त्रिसङ्गोर्वेदानुवचन वेदमनोच्याचार्यन्ते वासिनमनुशास्ति सत्यं वद धर्मं चरा स्वाध्यायान्मा प्रमदः आचार्याय प्रिगन्धनमाहृत्य प्रजातन्तु माप्यवच्छेत्सीः सत्यान्न प्रमदितव्य धर्मान्न प्रमदितव्य कुशलान्न प्रमदितव्य भूत्यैन प्रमदितव्य स्वाध्याय प्रवचनाभ्यां न प्रमदितव्य देवपितृकार्याभ्यान्न प्रमदितव्य मातृदेवो भव पितृदेवो भव आचार्यदेवो भव अतिथिदेवो भव यान्यनवद्यानि कर्माणि तानि सेवितव्यानि न इतराणि यान्यस्माकं सुचरितानि तानि त्वयोपास्यानि न इतराणि एके चास्मच्छ्रेयागंसो ब्राह्मणाः तेषां त्वजासनेन प्रश्वसितव्यम् श्रद्धया देयम् श्रद्धया देयम् श्रिया देयम् श्रिया देयम् भिया देयम् संविदा देयम् अथ यदि ते कर्म विचिकित्सा वा वृत्तविचिकित्सा वा स्यात् एतत्र ब्राह्मणाः सम्मर्षिणः युक्ता आयुक्ताः अलोक्षाधर्मकामाः स्युः यथा ते तत्र वर्तेरन् तथा तत्र वर्तेथाः तथाभ्याख्यातेषु एतत्र ब्राह्मणाः सम्मर्षिणः युक्ता आयुक्ताः अलोक्षाधर्मकामाः स्युः यथा ते तेषु वर्तेरन् तथा तेषु वर्तेथाः एष आदेशः एष उपदेशः एष वेदोपनिषत् एतदनुशासनम् एवमुपासितव्यम् एवमुचैतदुपास्यम् शन्नो मित्रः संवरुणः तन्नो भवत्वर्यमा शन्न इन्द्रो बृहस्पतिः तन्नो विष्णुरुक्रमः नमो ब्रह्मणे नमस्ते वायो त्वमेव प्रत्यक्षं ब्रह्मासि त्वामेव प्रत्यक्षं ब्रह्मावादिशम् कृतमवादिशम् सत्यमवादिशम् तन्मामावीत् तद्भक्तारमावीत् आवीन्मा आवीद्भक्तारम् ॐ शान्ति शान्ति शान्तिः மேடம்
सदा वेङ्कटेशं स्मरामि स्मरामि हरे वेङ्कटेश प्रसीद प्रसीद प्रियं वेङ्कटेश प्रयच्छ प्रयच्छ